इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीत त्रिपाठी। आदौ मुख्य वार्ताः। लोकसभया जलशक्ति मन्त्रालयस्य अनुदान याचिका पारिता। अद्य राज्यसभायां गृहमन्त्रालयस्य कार्यविषये चर्चा पुनः प्रारब्धा। अस्मिन् वर्षे भारतं क्षयरोगमुक्त राष्ट्रं भवितुं द्रुतगत्या अग्रे सरति इति स्वास्थ्य राज्यमन्त्रिणा अनुप्रिया पटेलेन उक्तम्। लण्डन् नगरे हीथ्रो विमानस्थानकं विद्युद् उपकेन्द्रे जातस्य भीषणाग्नेः कारणात् 24 होराभ्यः पिहितं जातम्। भारतेन 30-2000 वर्षे गुजरातस्य अहमदाबाद नगरे राष्ट्रमण्डल क्रीडायाः शताब्दीम् आयोजनार्थम् आधिकारिकरूपेण रुचिः प्रदर्शिता। अपि च सतत भविष्याय वनानां महत्वपूर्ण भूमिकायां जागरूकतां संवर्धयितुम् अद्य अन्ताराष्ट्रिय वन दिवसः आचर्यते। अथ वार्ताः विस्तरेण। प्रशासनेन जल जीवनोपक्रमस्य अन्तर्गतं साम्प्रतं यावत् देशस्य 52 लक्षाधिक 15 कोट्यधिकेषु ग्रामीणगृहेषु नलिका जलपूर्तिं कृतम्। लोकसभायां स्वीय मन्त्रालयस्य सम्बद्धानुदानानां याचना विषये चर्चायाः उत्तररूपेण केन्द्रीय जलशक्तिमन्त्री CR पाटिलः अवदत् यत् यदा 19-2000 वर्षे जलजीवनोपक्रमः प्रारब्धः तदा केवलं 3 कोटि ग्रामीण परिवारेषु नलिका जलसौविध्यः आसीत्। मन्त्रिणा उक्तं यत् यदि देशस्य प्रत्येकस्मिन् गृहे सुरक्षितं पर्याप्तं च पेयजलापूर्तिः भवति तर्हि प्रतिवर्षं प्रायः 36,000 लक्ष बालानां मृत्युं निवारयितुं शक्यते। कई राज्यों के अंदर जब 80 करोड़ घरों में जब एक कनेक्शन देना होता है तो कुछ तो छोटा मोटा तो कंप्लेन आएगी। हमारी कोशिश रहेगी कि कोई कंप्लेन ना आए, और कंप्लेन आएगी तो उसके ऊपर एक्शन आए। मैं उनको गारंटी पे दे रहा हूँ कि जो भी गड़बड़ी होगी, जो भी कमियां हो रही होगी, हम उसको भी जल्दी से हम कंप्लीट करने वाले हैं। श्री पाटिलः सूचितवान् यत् केन्द्रेण पेयजले सम्बद्धक्षेत्रेषु च वित्तसंकल्पनापत्रके गत UPA प्रशासनस्य अपेक्षया चतुर्गुणितं यावत् वृद्धिः कृता। अद्य राज्यसभायां गृहमन्त्रालयस्य कार्यविषये चर्चा पुनः प्रारब्धा। चर्चायां भागम् अगृह्णन् भाजपादलस्य डॉ सुधांशु त्रिवेदी अवदत् यत् गृहमन्त्रालयेन जम्मूकश्मीरतः 70,300 इति अनुच्छेदं निरस्तं कृत्वा देशस्य धर्मनिरपेक्षं कर्तुं कार्यं कृतम्। असौ महाकुम्भायोजनस्य अपि प्रशंसा कुर्वन् उक्तवान् यत् अस्य बृहदायोजनावधौ कापि अप्रिय घटना नाभवत्, यत् सुरक्षा सेनानां कार्यक्षमतां दर्शयति इति। अभी विश्व का सबसे बड़ा आयोजन कुंभ मेला हुआ। इसके लिए उत्तर प्रदेश की सरकार की तो प्रशंसा की जा सकती है, इसमें कोई दो राय नहीं है, परंतु यह भी सत्य है इतना बड़ा आयोजन हुआ और किसी प्रकार की कोई अप्रिय घटना, एक दुर्घटनावश होने वाली उस भगदड़ के अलावा, मैं मानता हूं इसके लिए सुरक्षा एजेंसियों की सतर्कता और उसके लिए गृह मंत्रालय की जो सजगता थी वो भी बधाई का पात्र है। दिल्ल्यां वर्धमानस्य अपराधस्य विषये कांग्रेस दलस्य सांसदः अजय माकन अवदत् यत् दिल्ल्यारक्षिबलं प्रत्यक्षतया गृहमन्त्रालयस्य अधीनम् आगच्छति। असौ उक्तवान् यत् दिल्ल्यां महिलानां, बालकानां, वरिष्ठनागरिकाणां च विरुद्धम् अपराधस्य दरं सर्वाधिकमस्ति। आम आदमी पार्टीति दलस्य संजय सिंहः अशेषे अपि देशे वर्धमानस्य अपराधस्य विषये प्रशासनम् उद्दिश्य प्रश्नम् अकरोत्। अकथयत् च यत् दिल्ली अपराधस्य केन्द्रं जातम्। केन्द्रीय गृहमन्त्री अमितः शाहः अद्य अवदत् यत् नरेन्द्रमोदी प्रशासनस्य आतंकवादस्य विरुद्धं शून्यं सहिष्णुता नीतिः अस्ति। असौ अवदत् यत् NDA प्रशासनेन जम्मूकश्मीरे आतंकवाद कारणेन सञ्जाता मृत्युसंख्या 70% यावत् न्यूनीकृता। सहैव आतंकवाद घटनासु अपि तीव्ररूपेण अपचितिः दृष्टा। श्रीशाह अवदत् यत् 70,300 इति अनुच्छेदं निरस्तं कृत्वा मोदी प्रशासनं
एकं संविधानम् एकः ध्वजः इति संविधाननिर्मातॄणां स्वप्नं पूरितम्। गृहमन्त्रिणा बलं प्रदत्तं यत् पूर्वम् आतङ्क्याक्रमणानाम् अनन्तरं किमपि कार्यं न कृतम् आसीत्, तथा च जनाः तान् विस्मरन्ति स्म। नरेंद्र मोदी जी के आने के बाद आतंकवाद के खिलाफ जीरो टॉलरेंस की नीति प्रधानमंत्री की है। मोदी जी के आने के बाद उरी और पुलवामा में हमला हुआ, 10 ही दिन में पाकिस्तान के घर में घुसकर सर्जिकल स्ट्राइक और एयर स्ट्राइक कर जवाब दिया। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। अस्मिन् वर्षे भारतं क्षयरोगमुक्तराष्ट्रं भवितुं द्रुतगत्या अग्रे सरति इति प्रशासनेन उक्तम्। देशे क्षयरोगप्रकोपस्य मानं 15,2000 वर्षे 37,200 प्रतिलक्ष जनसंख्यातः 23,200 वर्षे 95,100 प्रतिलक्ष जनसंख्यां यावत् प्रायः 7.17% यावत् न्यूनता गता अस्ति। लोकसभायां प्रश्नकालावधौ पूरकपत्राणाम् उत्तरं यच्छन्त्या स्वास्थ्य राज्यमन्त्रिणा अनुप्रिया पटेल इत्यनया उक्तं यत् 15,200 वर्षस्य अपेक्षायां 23,200 वर्षे क्षयरोगेण मृत्युमानेषु अपि 21% न्यूनता गता। लंदन नगरे हीथ्रो विमानस्थानकं विद्युद् उपकेन्द्रे जातस्य भीषणाग्नेः कारणात् 24 होराभ्यः पिधानं जातम्। विद्युदापूर्तिः बाधिता अस्ति। 16,000 गृहाणि विद्युद्रहिताः जाताः। इदं हीथ्रो विमानस्थानकं विश्वस्य व्यस्ततमेषु विमानस्थानकेषु अन्यतमम् अस्ति। केन्द्रीय कृषि कृषक कल्याण मन्त्रिणा शिवराज सिंह चौहानेन विपक्षिदलैः आग्रहः कृतः यत् यदि सांसदाः संसदि कृषि विषये चर्चायाः अवसरं दास्यन्ति तदैव कृषकाणां कल्याणाय कार्यम् अग्रे भवितुं शक्नोति इति। संसदः बहिः वार्ताहरैः सह वार्तालापं कुर्वन् श्रीचौहानः अवदत् यत् केन्द्रप्रशासनं संसदि कृषकाणां विषयेषु चर्चां कर्तुं सर्वदा सज्जमस्ति। सः अवदत् यत् कृषकाणां कल्याणं मोदी प्रशासनस्य सर्वोच्च प्राथमिकता अस्ति। 2004 से 2014 का बजट देख लीजिए, कुल मिला के 10 साल में जो कांग्रेस ने 10 बजट प्रस्तुत किए थे, बजट का प्रावधान था 1,51,277 करोड़ रुपया। और ये एनडीए की सरकार, आपने 1,51,000 करोड़ खर्चा किए थे, हमने 10,756 करोड़ रुपए का बजट प्रस्तुत किया। समुचित परिसीमन विषये प्रथमोपवेशनं श्वः चेन्नई नगरे भविष्यति। डीएमके दलस्य नेतुः मुख्यमन्त्रिणः च एमके स्टालिन इत्यस्य नेतृत्वे अस्मिन् उपवेशने आन्ध्रप्रदेश, केरल, कर्नाटक, तेलंगाना, ओडिशा, पश्चिमबंगेषु विभिन्नदलानां राजनीतिकप्रतिनिधयः नेतारः च सम्मिलिताः भविष्यन्ति। चर्चायाः प्रथमे चरणे परिसीमन संघवादं च समेत्य विभिन्न विषयेषु चर्चा भविष्यति। भारतेन 3,200 वर्षे गुजरातस्य अहमदाबाद नगरे राष्ट्रमण्डल क्रीडायाः शताब्दीम् आयोजनार्थम् आधिकारिकरूपेण रुचिः प्रदर्श्य वैश्विक क्रीडा कार्यक्रमाणाम् आतिथ्यं प्रति एकः प्रमुखपदक्षेपः उत्थापितः। भारतीय राष्ट्रमण्डल क्रीडा संघस्य अध्यक्षेण पीटी उषा इत्यनया सहमति प्रकटिता यत् अहमदाबादम् आतिथ्यं कर्तुं तत्परः अस्ति इति। अयं पदक्षेपः 36,200 वर्षे राष्ट्रमण्डल क्रीडाः समेत्य प्रमुखान् अन्ताराष्ट्रिय कार्यक्रमान् सुरक्षितुं भारतस्य व्यापक महत्वाकांक्षायाः अनुरूपमस्ति। अद्य अन्ताराष्ट्रिय वनदिवसः आचर्यते। अस्य वर्षस्य विषयः अस्ति वनानि खाद्यानि च इति वार्ताः।